श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसङ्क्षेपसुन्दरकाण्डं ततो रावणनीतायाः सीतायाः शत्रुकर्षणः एष पदमन्वेष्टुं चारणाचरिते पतिः यथा राघव निर्मुक्तः शरः श्वसनविक्रमः गच्छेत्तद्वद्वनिष्यामि लङ्कां रावणपालितां प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेतपादं सव्यं च शत्रूणां सतु मूर्धनि दृष्टमन्तः पुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः प्रविशन्निष्पतंश्चापि प्रपतन्नुत्पतन्नपि सर्वमय्यवकाशं स विचचार महाकपिः अशोकवनिकाचेयं दृश्यते या महाद्रुमा इमामभिगमिष्यामि न हीयं विचिता मया अशोकवनिकायां तु तस्यां वानरपुङ्गवः ततो मालिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः ददर्श शक्लुपच्छाद्रौ चन्द्ररेखामि वामलां तां समीक्ष्य विशालाक्षीमधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः अस्या देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति एवं सीता तदा दृष्ट्वा ह्यष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस च तं प्रभुं राजा दशरथो नाम रथकुञ्जरवाजिमान् तस्य पुत्रप्रियो ज्येष्ठस्तारादिपनिबाननः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मतां तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रवाजितो वनं ततस्त्वमर्षा पह्यता जानकी रावणेन तु समार्गमानस्तां देवीं रामः सीतामनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरं सुग्रीवेनापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः तस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अश्रौषं राघवस्याहं सेयमासादिता मया जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनं तामब्रवीन्महातेजा हनुमान् मारुतात्मजः अहं रामस्य सन्देशात् देवी दूतस्तवागतः वैदेही कुशली रामस्त्वां च कौशलमब्रवीत् लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरः प्रियः सा तयोः कुशलं देवी निशम्य नरसिंहयो प्रीतिसंहृष्ट सर्वाङ्गी हनुमन्तम् अताब्रवीत् कल्याणी बत गातेयं लौकिकी प्रतिभाति मे येति जीवन्तमानन्दो नरं वर्षतदादपि भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् परश्रितं वाक्यं सीता प्रत्ययकारणात् रामनामाङ्कितं चेदं पश्य देवङ्गुलीयकं प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना गृहीत्वा प्रेक्षमाणा सा भर्तुकरविभूषिणां भर्तारमिव सम्प्राप्तं जानकी मुदिताभवत् तातो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ ततस्तु हनुमान् वीरो बभञ्च प्रमदावनं दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिश्रितां सर्वरक्षसां वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैः पटैः तैलेन परिशिच्यात तेऽग्निं तत्रावपातयन् दीप्यमाने ततस्तस्य लाङ्गूललाग्रे हनुमतः राक्षस्यस्ता विरूपाक्षः शंशुर्देव्यास्त
प्रियं मङ्गलाभिमुखी तस्य सा तदासीन् महाकपेः उपतस्थे विशालाक्षी प्रयता हव्यवाहनं यद्यस्ति प्रतिशुश्रूषा यद्यस्ति चरितं तपः यदि वात्स्येक पत्रीत्वं शीतो भव हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रुदेन त्रिपुरं यथा एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत् ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठं मरिमर्दनः निपपात महेन्द्रस्य शिखरे पादपाकुले दृष्टा सीतेति विक्रान्तः संक्षेपणन्यवेदयत् प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रं परित्यज्य पुप्लुः प्लवगर्षभाः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमां च महाबाहो प्रणम्य शिरसा ततः नियतामक्षतां देवी राघवाय न्यवेदयत् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदाय देव्यां चाख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रः शशंस वसिष्ठो वामदेवश्च जाबालिरथ काश्यपः कात्यायनः सुयञ्जश्च गौतमो विजयस्तथा अभ्यषिञ्चन् नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं शुभं च श्रोतव्यमेता नित्यमेन शब्दिः आख्यानमोजस्करं रुद्धिकामैः इति श्री संक्षेपसुन्दरकाण्डं समाप्तम्।